व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य तत्रापि एकाचो द्वे प्रथमस्य इति सूत्रविषये विचारः प्रचलति। प्रसंगः अत्र वर्तते स्थाने द्विर्वचनं दुःप्रयोगो वा। अस्यां विचारपरम्परायां तावत् द्विप्रयोगविषयेऽपि कश्चन दोषः अत्र उत्थापितः। इड् दीर्घप्रतिषेधश्च इति दोषः। सूत्रं वर्तते ग्रहो लिटि दीर्घः। तो एतत् सूत्रं यत् वर्तते तच्च एकाचः ग्रहेः विहितस्य इटः दीर्घं विदधाति। तेन तत्र लुट् लकारे ग्रहिता ग्रहीता इति रूपद्वयम् एवं ग्रहीष्यति ग्रहीष्यति इति लिट् लकारे रूपं भवति। अत्र दोषः कः स्यात्? अत्र भाष्यकारः यत् उदाहरणं दत्तवान् तत् यङ्लुगन्तात् ग्रहधातोः यदा त्रिच् प्रत्ययः भवति, तुमुन् प्रत्ययः भवति, तत्र ग्रहो लिट दीर्घ इत्यनेन दीर्घः स्यात्। यतोहि अत्र यदा अत्र एकादेशः क्रियते दुर्वचन स्थाने इति भवति एवं आदेशः क्रियते तदा अत्र ग्रहो लिट् इति सूत्रेण ग्रहपदेन जरि गृह इत्यस्य यङ्लुगन्तस्य धातोः ग्रहणात् ग्रहो लिट् इति दीर्घः स्यात्। तेन जरि गृहीता जरि गृहीतुम् इति रूपं स्यात्। अत्र एवम् अत्र कृतं वर्तते। अत्र द्विप्रयोग विषये स्वीकारे अयं दोषः भवति। दिस् तत्र स्थाने द्विर्वचन इति प्रसंगे तत्र न भवति इति कथनं वर्तते भाष्यकारस्य। अतएव अत्र अग्रे भी विचार भवति। स्थाने द्विर्वचने समुदाय से समुदायः आदेशात् तत्र संप्रमुग्धत्वात् प्रकृति प्रत्ययस्य नष्टः ग्रहीः इति वदति। अर्थात यदा द्विप्रयोग द्विर्वचनम् इति तदा अत्र ग्रहो लिटि दीर्घस्य प्राप्ति। स्थाने द्विर्वचनम् इति यदा उच्यते तदा स्थाने द्विर्वचने समुदायः आदेशः
तदा संप्रमुग्धत्वात् प्रकृति प्रत्ययस्य नष्टः ग्रही अतः ग्रह इति पदेन तस्य ग्रहणं न स्यात् इति कृत्वा अत्र दीर्घापत्तिर्न भवितुमर्हति इति समाहितवान् या आक्षिप्तवान् पूर्वपक्षे। तस्य समाधानं वदति भाष्यकारः द्विप्रयोगे चापि द्विर्वचने न दोषः। द्विप्रयोग रूपे द्विर्वचने अपि दोषः न भवति। कथं? ग्रहिणा अंगम विशेषयिष्यामः। अत्र अंगस्य इत्यस्य अधिकारः। तर्हि एकाचः विहितस्य अंगस्य ग्रहे अंगस्य इति एवं रूपेण तत्र स्यात्। यदा अंगस्य इति भवति तदा ग्रहे अंगात् इति एवं रूपेण स्यात्। ग्रहे एकाचः ग्रहे अंगात् विहितस्य इटः दीर्घः इति तत्र भवति। तो ग्रहिणा अंगम विशेषयिष्यामः ग्रहे अंगात् इति ननु च एकैकमपि अत्र अंगम। अत्र एकैकमपि अंगम भवति। समुदाय या वाक्य परिसमाप्ति तया अंग संज्ञा भविष्यति। अंग संज्ञा विधायकं सूत्रं वर्तते यस्मात् प्रत्यय विधिस्तदादि प्रत्ययंगम। तत्र समुदाय वाक्य परिसमाप्ति यदा भवति तदा अंग संज्ञा भविष्यति। समुदाय से अंग संज्ञा भविष्यति अर्थात द्वित्व विशिष्टस्य समुदाय संग संज्ञा भवति तदा तत्र अयं विचारः भवति। कुत एतत् अर्थात किमर्थे एवं क्रियते उच्यते शास्त्राहानेः। एवं ही क्रियमाणे शास्त्रम अहीनम भवति अर्थात शास्त्र प्रवृत्तिर्भवति शास्त्रस्य अप्रवृत्तिर्न भवति इत्यर्थः। अत्र कैयटस्य कश्चन विचारः। कैयटः पूर्वम् अत्र जरि गृहीता इत्यस्य विषये वदति यत् तत्र ग्रह धातोः यज्ञलुगन्तात् जरि गृह इत्यस्मात् अंगात् अत्र त्रिच प्रत्ययः भवति समुदायस्य ग्रहणात् न तु ग्रह इत्यस्य ग्रहणं भवति। विशेषण सामर्थ्यात् ग्रह इत्यस्य ग्रहणाभावात् ग्रहो लीट् इत्यनेन इत्यस्य प्रवृत्तिर्न भवति इति उक्तं वर्तते ग्रहिणा अंगम इति विचारात्। तो यथाश्रुत रूपांगीकरणम तो विशेषण सामर्थ्यादि यथाश्रुत रूपांगीकरणम विशेषण सामर्थ्यात् अतः ग्रहे अंगस्य विशेषणात् यस्मात् त्रिच प्रत्ययः तादृशः समुदायः अंगत्वेन गृह्यते। अत्र त्रिच इति प्रत्ययः न गृहात् विहितः अपितु जरि गृह इत्यस्मात् विहितः अतः अंग संज्ञकं जरि गृह इति भवति न तु ग्रही अतः ग्रहोलिट् इति सूत्रस्य प्रवृत्तिर्न भवति इति समाहितम् अनेन। नागेशः अपि तत्र किञ्चित् वदति। सः कथयति उक्तरीत्या ग्रहेः इति विहित विशेषणं त्रिचा गरिगृह इत्यंगम न तु केवलः ग्रही। यद्यपि एकदेश विकृत न्यायेन जरिगृह इत्यस्यापि ग्रहणं भवितुमर्हति तथापि अंगत्वं जरिगृह इत्यस्यै भवति न तु ग्रहेः। अनया रीत्या अत्र दोषः वार्यते। अत्र कैयटः यत् कथितवान् विशेषण सामर्थ्यादि यथा श्रुत रूपांगीकरणम् एतद्विषये समाधानं किं नाम तस्य व्याख्यानं करोति नागेशः। अंगस्य विभक्ति विपरिणामेन विशेषण सामर्थ्यात् इत्यर्थः। अन्यथा अंग निमित्तावयवस्य इटः इति षष्ठ्यैव व्याख्यायेत इति भावः। ग्रहेरत्र विषये अंगत्व अव्यभिचाराच्च अंगत्वस्य अव्यभिचारः। अग्रे तावत् यथा श्रुत रूपांगीकरणम्
एतस्य किं तात्पर्यं? कैयटग्रन्थस्य नागेशः कथयति सूत्रश्रुतानुपूर्विग्रहेः विहितस्य इटः दीर्घः भवति। तो सूत्रे या आनुपूर्वी कथिता वर्तते स ग्रह इति आनुपूर्वी वर्तते, न तु जरि गृह इत्यानुपूर्वी। अतः अत्र ग्रहे एव ग्रहणं भवति ग्रहो लिट् दीर्घा इत्यनेन, न तु जरि गृह इत्यस्य। अन्यथा नित्यत्वात् संप्रसारणे गृहीतम् इत्यस्य असिद्धि इति एतद् भाष्य कैयटयोः विहित विशेषणत्वे एव तात्पर्यम्। एकाच यतोहि यः सूत्रं ग्रहो लिटि दीर्घा इति वर्तते तस्य अर्थः भवति एकाचः अङ्गस्य ग्रहेः विहितस्य इटः दीर्घः। अत्र एकाचः अपि नास्ति, ग्रह अपि नास्ति, रूपः अङ्गः यस्मात् तत्र त्रिच् विहितः स्यात्। अपि तु त्रिच् विहितः कस्मात्? जरिगृह इत्यस्मात्। अङ्गसंज्ञापि तस्यैव भवति, तत्र एकास्त्वमपि नास्ति। अस्मात् हेतोः ग्रहो लिट् दीर्घा इति सूत्रस्य प्रवृत्तिरेव नास्ति इति नागेशः व्याख्यातवान्। तो सूत्रानुपूर्वीकग्रहेर्विहितस्य इटः दीर्घः इत्यर्थः इति भावः। अत्र तु यङन्ताद् विहितः न तु ग्रहे हि तात्पर्यम्, अन्यथा नित्यत्वात् सम्प्रसारणे गृहीतम् इत्यस्य असिद्धिः इति एतद् भाष्यकैयटोः विहित विशेषणत्वेव तात्पर्यम्। एकाचः अङ्गात् इति वत् अस्यापि भाष्यस्य तत्रैव व्याख्यायाम् उचितत्वात् एव रूपेण अत्र समाहितवान्। अग्रे तावत् तुः प्रयोगपक्षे कश्चन अपरोऽपि दोषः अत्र उच्यते। पदादिविधिप्रतिषेधश्च। पदादिलक्षणविधेः प्रतिषेधः वक्तव्यः। कश्च पदादिलक्षणविधिः यत्र विगृहीतः वर्तते उच्यते सात् पदाद्योः। तो सात् पदाद्योः इति यत् सूत्रं वर्तते तत् सत्वस्य तथावत् तत्र विषये एतत् सूत्र सम्बन्धी विचारः वर्तते। अत्र सूत्रमेतत् कथयति यत् पदादौ स्थितः यः सकारः तस्य षत्वं न भवति। अत्र एतत् सूत्रस्य अत्र अयं विषयः वर्तते। पदाद्योः सात् षत्वं न भवति, सस्य सत्वं न स्यात्। यदा अत्र तत्र सूत्रे उदाहरणं दधि सिञ्चति इति दत्तं वर्तते, अत्रापि तथैव वदति सात् पदाद्योः इति षत्वप्रतिषेधः प्राप्नोति। स्थाने द्विर्वचने सति न दोषः। समुदाय आदेशः तत्र संप्रमुग्धत्वात् प्रकृति प्रत्ययस्य नष्टः स पदादिर्भवति। अत्र यदा स्थाने द्विर्वचनः इति पक्षः नाश्रीयते, द्विप्रयोगः इति पक्षः आश्रीयते, तर्हि पदादिलक्षणविधेः प्रतिषेधो वक्तव्यः। पदादिलक्षणविधेः तत्र प्रतिषेधः वक्तव्यः, अर्थात् तत्सूत्रस्य प्रवृत्तिर्न भवेत् इति वक्तव्यः। कुत्र? शिशे च सुष्वाप। शिच सिंचने धातु वर्तते, स्वप शयने वर्तते। अत्र लिट् लकारः शिशेच इति जातं, सुष्वाप इति जातम्। अत्र शिशेच इति यः षकारः
मूर्धन्य षकारः सुष्वाप इत्यत्र यः मूर्धन्य षकारः तत्र षत्वं न स्यात् सात्पदाद्यो इति सूत्रेण निषेधः स्यात्। एतद्विषये यत् उक्तं यत् स्थाने दुर्वचन पक्षे समुदाय समुदाय आदेशात् तत्र संप्रमुग्धत्वात् प्रकृति प्रत्ययः नष्टः। यतो हि तत्र तादृश प्रतीति न भवति इति कृत्वा तत्र पदादित्वं न भवति इति कृत्वा तत्र न दोषः द्विप्रयोगपक्षे। अतः द्विप्रयोगपक्षे दोषस्तु भवति किन्तु दुर्वचन स्थाने दुर्वचनपक्षे दोषः न भवति। समाध्येतयोः द्विप्रयोग इति पक्षः नाश्रयणीयः दोषस्य सत्त्वात् इति पुनः अपि एषा शङ्का अत्र जिज्ञासा वा आक्षेपो वा विहितः पूर्वपक्षिणा। अत्र समाधानं दीयते भगवता भाष्यकारेण द्विप्रयोगे चापि दुर्वचनेन दोषः। कथं? यतो हि पदादि इत्युक्तं वर्तते। पदादित्वं नाम किम्? तो पद संज्ञा केन सूत्रेण भवति? सुप्तिगन्तं पदम्। अत्र दुष्प्रयोगपक्षेपि तत्र सुबन्तस्य तिगन्तस्य अत्र पदसंज्ञा भविष्यति। कथं भूतस्य तिगन्तस्य पदसंज्ञा भवति? तिगन्त तदादि सुबन्तस्य पदसंज्ञा भवति। कथमिति चेत् यस्मात् सुप्तिं विधिः तदादि सुबन्तं तिगन्तं च। अर्थात सुबन्त तदादि तिगन्त तदादि समुदायस्य पदसंज्ञा भवति। अत्र पदत्वं स्वश्वाप इति भवति, सिषेच इति भवति, न तु शेच मात्रस्य स्वाप मात्रस्य। फलतः पदादित्वं सिषेच इति सीति सकारे सुश्वाप इति सुघटके सकारे वर्तते, न तु श्वाप इत्यत्र षकारे शेच इत्यत्र षकारे। अस्माद्धेतोः अत्र सात्पदाद्यो हि सूत्रेण निषेधात् सिसेच इत्यत्र सिघटकस्य इकारस्य सिघटकस्य सकारस्य सुश्वाप इति सुघटकस्य सकारस्य षत्वं न भवति इत्येव रूपेण समाहितम्। यस्मात् सुप्तिं विधि तदादि सुबन्तं तिगन्तं च ननु च एकैकस्माद् अपि अत्र सुप्तिं विधि। एवं अत्र एव नास्ति। एकैकस्मात् अर्थात एकस्मात् शच इत्यस्मात् एकस्मात् सिच इत्यस्मात् स्वप इत्यस्मात् अत्र भवति द्वितीये सति। अपितु समुदाये या वाक्य परिसमाप्ति तदा पदसंज्ञा भविष्यति। समुदाय द्वित विशिष्ट प्रकृति प्रत्यय समुदायः भवति तस्य पदसंज्ञा भवति। कुत एतत्? शास्त्र अहानेः। एवं रीत्या शास्त्रम् अहीनं भवति, अर्थात व्यर्थं न भवति इत्यर्थः। शास्त्राहानेः एवं ही शास्त्रम् अहीनं भवति। अत्र एकं तत्र पद्यमपि पठितं भगवता भाष्यकारेण। तावेव सुप्तिङौ यौ ततः परौ सैव च प्रकृतिराद्या आदिग्रहणं च कृतं समुदाय पदत्वमेतेन। एतस्य व्याख्यां विदधाति कैयटः। तावेव सुप्तिङौ, तौ एव इति परिहारान्तरम् इति वदति। उच्चारण क्रियायाः एव द्वित्वं न तु उच्चार्यमाण शब्दस्य। द्वित्वं कस्य भवति? उच्चारण क्रियायाः एव द्वित्वम्। उच्चार्यमाणस्य शब्दस्य द्वित्वं न भवति। अर्थात यदा वयं तस्य उच्चारणं कुर्मः तदा वारद्वयं पठामः इति तात्पर्यम्। द्विप्रयोग इति पक्षे
उच्चारण क्रियायाः एव द्वित्वं न तु उच्चार्यमाणस्य शब्दस्य द्वित्वं। ततश्च एकस्मादेव प्रत्ययविधि, अर्थात केवलं स्वप इत्यस्मात् सिच इत्यस्मादेव प्रत्ययविधीयते। सिच प्रथम सिच तत्र द्वित प्राप्तस्य सिच सिच इत्यत्र प्रथमात् सिच शब्दात् द्वितीया सिच धातु प्रथमात् सिच धातुः द्वितीया सिच धातुः प्रथमात् तत्र स्वप धातुः द्वितीया स्वप धातुः एवं न भवति। अभी तो प्रकृति एकैव वर्तते। फलतः अत्र एकस्मादेव प्रत्ययविधि न तु द्वाभ्याम इत्यत्र। अतः अंग संज्ञा पद संज्ञा केवलम एकस्यैव भवति तत्र तथा भूतस्य प्रत्येकं न भवति। अतएव अत्र कैयटः कथयति ततश्च एकस्मादेव प्रत्ययविधि न तु द्वाभ्याम इति एकैव अंग संज्ञा पद संज्ञा च इति नास्ति दोषः। एकैव अंग संज्ञा वर्तते, एकैव पद संज्ञा वर्तते। तो पदादित्वम् अत्र शेच इति सकारे सोप इति शकारे वा नास्ति। अतः न कश्चन दोषः, न तत्र षत्वविधेः निषेधः। आदिग्रहणं चेति यद् व्याख्यानं वर्तते तस्य विषये उच्यते। प्रत्ययग्रहणे यस्मात् स विहितस्तदादेः तदन्तस्य ग्रहणम् इति रीत्या तादृश प्रकृति प्रत्यय विशिष्ट समुदायस्य शेच इति सश्वाप इति तिङन्त तदातित्वेन गृह्यते इति तात्पर्य। समुदाय पदत्वमेतेन असात् शेच इति शब्दस्य पद संज्ञा न तु सेच इति शब्दस्य तद अवयवस्य इति अग्रे तावत् तत्र प्रश्नः भवति। नन्वेवं विभेदिता इति स एव एकाच धातुः इति इट प्रतिषेधः प्राप्नोति। यतो हि स एव एकाच धातुः यः तो एकाच उपदेशनुदात्तात् इत्यनत् अत्रापि इट विधेः निषेधः प्राप्नोति। तेन यथा अत्र भेत्तारो भेत्तारः इति भवति तथैव अत्रापि वे भित्ता इति स्यात्, वे भिदिता इति न स्यात्। एवं कश्चन तत्र जिज्ञासितवान्। तदा कैयटः कथयति नैष दोषः उच्चारण भेदात् विरोधि संख्या प्रादुर्भावात् पूर्व संख्या कृत व्यपदेश निवर्तनात्। यतो यत्र उच्चारण भेदात् विरोधि संख्या प्रादुर्भावात्, उच्चारण भेदात् विरोधि संख्या प्रादुर्भावात् तत्र एक संख्या आसीत्, एकाचिति आसीत्, अर्थ विरुद्ध संख्या द्व्यचिति वर्तते। तो विरुद्ध संख्या अत्र प्रादुर्भावात् पूर्व संख्या कृत व्यपदेश निर्वर्तनात्। तो पूर्व संख्या कृत यह व्यपदेशः व्यवहारः तस्य निवर्तनं भवति। तथा च गिरणा इत्यादौ सावेकाचः इति विभक्ते उदात्तत्वं न भवति। तदत्रावृत्ति भेदात् रूपद्वयम् आश्रित्य समुदाये वाक्य परिसमाप्तिः कथिता वर्तते। अतः रूप भेदानांगीकरणे तु तौ एव सुप्तिङ्गौ इति द्वितीयः परिहारः अत्र स्वीकरणीयः। एवं रूपेण एतस्य व्याख्यानं कैयटः विहितवान्। तो इत्थं यः विचारः अत्र एकाचिद्वै प्रथमस्य सञ्जातः। यत्र पक्षद्वयम् स्थापितं स्थाने दुर्वचनं वा द्विप्रयोगो वा, दुष्प्रयोगपक्षेऽपि अनेके दोषाः प्रदत्ताः, स्थाने दुर्वचन पक्षेऽपि अनेके दोषाः दत्ताः। किन्तु भाष्यकारः स्थाने दुर्वचने पक्षे ये दोषाः समागताः तेषां परिहारः सम्यक्तया नैव जातः, किन्तु दुष्प्रयोग पक्षे
द्विर्वचनं द्विप्रयोगः इति पक्षे ये दोषाः आक्षेपः वा उत्थापितः तेषां समेषां समाधानं भाष्यकारः विहितवान्। अनेन ज्ञायते भाष्यकारस्य अभिप्रेतपक्षः द्विप्रयोग एव वर्तते, स एव सिद्धान्तपक्षः इति स्वीकरणीयम्। यदा भाष्यकृता स्वीकृतं तर्हि अस्माभिः अपि स्वीकरणीयमेव, यतो हि तत्र न कश्चन दोषः, अतएव स सिद्धान्तितः भवति। अग्रे तावत् अपरं सूत्रं वर्तते अजादेर्द्वितीयस्य इति सूत्रमस्ति। अजादेर्द्वितीयस्य इति सूत्रम् अपि द्वितीयविधायकं वर्तते, नियमसूत्रम् अपि भवति तयारीत्या। अपवादः भवति एकाचे द्वे प्रथमस्य इति अधिकारस्य अपवादः भवति अजादिर्द्वितीयस्य। अतः अत्र एतत् सूत्रस्य व्याख्यानं पूर्वं काशिकारीत्या अस्माभिः विधीयते। काशिकाकारः एतत् सूत्रविषये किं प्रतिपादयति? प्रथम द्विर्वचनापवादोऽयम् इति वदति। अत्र यद्यपि अधिकारसूत्र विषये सामान्येन अपवाद निषेध व्यवस्था तथा न वर्तते, स्वतंत्रतया अधिकारसूत्राणि उत्तरसूत्रेषु स्वरितत्व प्रतिज्ञाबलात् अनुवर्तन्ते। तथापि क्वचित् लक्ष्याणि आश्रित्य लक्ष्यभेदस्य तथा रूपस्य सत्वात् इष्टस्थले अपवादत्वमपि दृश्यते। यथात्र एकाचे द्वे प्रथमस्य इति सामान्यं सूत्रम् अधिकारसूत्रं कथितं, तदनन्तरम् अजादेर्द्वितीयस्य। अतएव केचन अन्ये वैयाकरणाः पाणिनिभिन्नाः सूत्रकाराः ये सन्ति भोजराजप्रभृतयः, ते एकाचे द्वे प्रथमस्य अजादेर्द्वितीयस्य इति एकमेव तत्र सूत्रं कृतवन्तः। एवं अतः तत्र अपवाद उत्सर्गयोः चर्चैव नास्ति। किन्तु अत्र सूत्रकारः पृथक् पृथक् सूत्रं कृतवान्। एकाचे द्वे प्रथमस्य अजादेर्द्वितीयस्य। अजादेर्द्वितीयस्य इति यत् सूत्रं तत् एकाचे द्वे प्रथमस्य इत्यस्य अपवादरूपं भवति। अतएव अत्र काशिकाकारः कथयति प्रथम द्विर्वचनापवादोऽयम्। अजादेः धातोः द्वितीयस्य एकाचः द्विर्वचनम् अधिक्रियते इति सूत्रार्थः भवति। यः एवं भूतः धातुः अजादिः भवति तत्र प्रथमस्य एकाचः द्वे न भवति भवतः, अपितु द्वितीयस्य एकाचः द्वे भवतः इति तात्पर्यम्। अत्र प्रश्नः एकः उदेति, कश्चन एवं भूतः अजादि धातुः यश्च एकाच् वर्तते, तर्हि तस्य यः एकाच् स तु प्रथमैव। तत्र अजादेर्द्वितीयस्य प्रवृत्तिः भवेद् वा न वा भवेत् इति प्रश्नः भवति। एतस्य तात्पर्यम् इदं वर्तते यत् एकाचे द्वे प्रथमस्य इति प्रथमत्वमपि तथैव चरितार्थं भवति यत् बहुवचकः धातुः भवति। एवमेव अजादेर्द्वितीयस्य इत्यस्यापि चरितार्थः तथैव भवति यदा बहुवचकः धातुः भवति। एकाचे वर्तते तत्र पचपठ इत्यत्रापि प्रथमस्य यन्निर्धारणं
व्यविदेशद भावे नहीं भवति इति एकाचदे प्रथमस्य इति सूत्रे भाष्ये का भाष्यकारेण प्रतिपादितम्। एवं अजादेर द्वितीयस्य इत्यस्यापि चरितार्थता यत्र अजादिः धातुः बहुवचकः भवति तदैव भवति। यदा एकाच वर्तते तत्र प्रथमस्यैव एकाचः द्वित्वं भवति इति बोध्यम्। अत्र अजादि इत्यस्य किं तात्पर्यम्? अच आदिः यस्य धातोः तत् अवयवस्य द्वितीयस्य एकाचः द्वे भवतः। एतस्य उदाहरणमत्र सन्नन्त धातोः दत्तं वर्तते। यथा अतिशयेन अटति, अटितुं क्षम्यताम्, अटितुम् इच्छति, अटितिषति। अत्र अट धातुः वर्तते। अत्र अट धातोः सन् प्रत्ययः इडागमः। अत्र प्रथमः एकाच अ इति भवति, द्वितीयः एकाच अत्र टी इति भवति। अतः टी इत्यस्य द्वित्वं भवति। तेन अटि तिषति एवं अश् भोजने धातुः अशिशिषति एवं ऋगतौ धातोः अरिरिषति एवं रूपेण तत्र एतेषां प्रयोगाः एते प्रयोगाः अत्र दत्ताः वर्तन्ते अजादिर्द्वितीयस्य। अग्रे तावत् काशिकाकारः व्याख्याने कथयति अरतेः स्मि पुंग ज्वशां सनि इति सूत्रेण अत्र रि धातुः अत्र इट् विधानं भवति। तस्मिन् कृते गुणे रपरत्वे च द्विर्वचने इति स्थाने भावः प्राप्नोति। तत्र प्रतिविधानं द्विर्वचन निमित्तः अचित्युच्यते। न चात्र द्विर्वचनं निमित्तम् इट् किन्तर्हि कार्ये वर्तते। अतः अत्र निमित्तत्वेन इटः ग्रहणं न भवति। फलतः यतोहि तत्र एका परिभाषा वर्तते, कार्यमनुभवन् हि कार्ये निमित्ततया नाश्रीयते। यत् कार्ये कार्यम् अनुभवति तस्य निमित्तेन आश्रयणं भवति। अत्र टी इत्यत्र यः इ वर्तते सः इडागमः। यतोहि सः द्वित्वरूपं कार्यम् अनुभवति इति कृत्वा अत्र यद्यपि इडागमः सन् उद्दिश्य विहितः, अतः सन् यदागमः तद्गुणीभूता तद्ग्रहणेन गृह्यन्ते इति रीत्या सनः अवयवः भवति। तथापि सः कार्यम् अनुभवति। यतोहि अत्र द्वित्वविधायकं यः सूत्रं वर्तते संज्ञगो सनन्तस्य यगन्तस्य च द्वित्वं भवति इति तत्र तात्पर्यं वर्तते। अतः कार्यं भवन् अत्र वर्तते टी इति तस्य द्वित्वं भवति। दुर्वचने अत्र अतएव अत्र न च कार्ये निमित्तत्वेन आश्रियते इति प्रतिपादितम्। तथा हि किंगित निमित्तयो गुणवृद्ध्यो प्रतिषेधः विधीयमानः शयिता इत्यत्र न भवति। न हि कारिणः शीघः गुणं प्रति निमित्तभावः एवं रूपेण अत्र समाहितम्। अग्रे तावत् काशिकाकारः व्याख्याति अत्र केचित् अजादेः इति कर्मधारयात् पंचमीम् इच्छन्ति। धातोः विशेषणो भवति, अभी तु कर्मधारं कृत्वा अच् असौ आदिः इति अजादिः धातुः। तो कर्मधारयात् पंच अजादेः इत्यत्र पंचमी, अर्थात अच्छासौ आदिश्च इति अजादि तस्मात् अजादेः उत्तरस्य एकाचः द्वे भवतः। तेषां द्वितीयस्य इति विस्पष्टार्थ इति द्रष्टव्यम् एवं रूपेण समाहितवान्। इत्थं काशिका ग्रन्थे एतत् सूत्रं व्याख्यातं। भाष्ये अत्र कीदृशः विचारः एतद्विषये वयं तत्र आगामिनि दिने एतद्विषये विचारं करिष्यामः। अद्य अत्रैव विरम्यते।
सर्वेभ्यो नमः। जयतु संस्कृतम, जयतु भारतम।